ओम हनु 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 हनुमते नमः। आज आप हनुमान शत्रुंजय महास्तोत्र का श्रवण करने जा रहे हैं, जिसे हमने 5 बार श्रवण के लिए उपलब्ध कराया है। यह स्तोत्र नित्य प्रतिदिन सुनने और पाठ करने से सभी प्रकार के शत्रुओं पर विजय प्राप्त होती है और हर तरह का शत्रु समाप्त हो जाता है। हमारे चैनल पर हर तरह के मंत्र और स्तोत्र बिना म्यूजिक के श्रवण कराने का प्रयास किया जाता है। आशा है कि आपको इससे लाभ मिल रहा होगा। यदि हमारे वीडियो आपको पसंद आ रहे हैं तो हमें कमेंट करके बताएं। यदि आप म्यूजिक के साथ मंत्र सुनना पसंद करते हैं तो भी हमें कमेंट में अवश्य लिखें। हम आपके सुझावों के आधार पर सुधार करने का प्रयास करेंगे। सुनते रहिए दिव्य हनुमान स्तोत्र। धन्यवाद। शत्रुञ्जय हनुमतस्तोत्रम्। ॐ श्रीमन्तं हनुमन्तमार्तरिपुभिद्भूभृत्तरुभ्राजितं चाल्पद्बालधिबन्धवैरिनिचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिसङ्गनेत्रनलिनं भूभङ्गमङ्गस्फुरा रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्र मौञ्जजिन् युगदेहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तं कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथानीय स्वाहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थये प्रार्थितं हनुमानञ्जनीशूनो महाबलपराक्रम लोलं लाङ्गूलपातेन ममारातीन्निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलं लाङ्गूलपातेन ममारातीन्निपातय अच्छयन्नपि पिङ्गाक्ष क्षितिशोकभयङ्कर लोलल्लाङ्गूलपातेन ममारातीन्निपातय रुद्रावतार संसार दुःखभारापहारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय श्रीरामचरणाम्भोज मधुपायतमानस लोलल्लाङ्गूलपातेन ममारातीन्निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममारातीन्निपातय सीता विरहबारीस मग्न सीते सतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय रक्षो राज प्रतापाग्नि दह्यमान जगद्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय ग्रस्ताशेष जगत्स्वास्थ राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातीन्निपातय पुच्छगुच्छ स्फरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जगन्मनो दुरुल्लङ्घ पारावारविलङ्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय स्मृतमात्र समस्तेष्टपूरक प्रणत प्रिय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रात्रिञ्चर चमूरासि कर्तनैक विकर्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जानकी जानकी जानि प्रेम पात्र परन्तप लोलल्लाङ्गूलपातेन ममारातीन्निपातय भीमादिक महावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय वैदेही विरहक्ला रामरोषैक विग्रह लोलल्लाङ्गूलपातेन ममारातीन्निपातय वज्राङ्ग नखदंश्रेष्ठ वज्रि वज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममारातीन्निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातीन्निपातय। निपातय लक्ष्मण प्राण संत्राण त्राता तीक्ष्ण करान्वय लोलल्लाङ्गूलपातेन ममारातीन् निपातय रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममारातीन् निपातय द्रोणाचल समुच्छेप समुच्छिप्तारि वैभव लोलल्लाङ्गूलपातेन ममारातीन् निपातय सीताशीर्वाद संपन्न समस्ता भयवाक्षत लोलल्लाङ्गूलपातेन ममारातीन् निपातय इत्येवमस्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठे स्वयं यः स शीघ्रमेवास्त समस्त शत्रुः प्रमोदते मारुतज प्रसादां श्रीमन्तं हनुमन्तमार्तरिपुभित् भूभृत्तरुभ्राजितं चाल्पद्बालधिबन्धवैर्निचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिसङ्गनेत्रनलिनं भूभङ्गमङ्गस्फुरत् रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्र मौञ्जजिन्युगदेहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तं कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथानीय स्वाहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थये प्रार्थितं हनुमानञ्जनीशूनो महाबलपराक्रम लोलं लाङ्गूलपातेन ममारातीन्निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय अच्छयन्नपि पिङ्गाक्ष क्षितिशोकभयङ्कर लोलल्लाङ्गूलपातेन ममारातीन्निपातय रुद्रावतार संसार दुःखभारापहारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय श्रीरामचरणाम्भोज मधुपायतमानस लोलल्लाङ्गूलपातेन ममारातीन्निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममारातीन्निपातय सीता विरहबारीस मग्न सीते सतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय ग्रस्ताशेष जगत्स्वास्थ राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातीन्निपातय पुच्छगुच्छ स्फरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जगन्मनो दुरुल्लङ्घ पारावारविलङ्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय स्मृतमात्र समस्तेष्टपूरक प्रणत प्रिय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रात्रिञ्चरचमूरासि कर्तनैकविकर्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जानकी जानकी जानि प्रेम पात्र परन्तप लोलल्लाङ्गूलपातेन ममारातीन्निपातय भीमादिक महावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय। पराति निपातय वैदेही विरहक्ला राम रोषैक विग्रह लोलल्लाङ्गूलपातेन ममाराति निपातय वज्राङ्ग नखदंश्रेष्ठ वज्रि वज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममाराति निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममाराति निपातय लक्ष्मण प्राण सन्त्राण त्राता तीक्ष्णकरान्वय लोलल्लाङ्गूलपातेन ममाराति निपातय रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममाराति निपातय द्रोणाचल समुच्छेप समुच्छिप्तारि वैभव लोलल्लाङ्गूलपातेन ममाराति निपातय सीताशीर्वाद सम्पन्न समस्ता भयवाक्षत लोलल्लाङ्गूलपातेन ममाराति निपातय इत्येवमस्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठे स्वयं यः स शीघ्रमेवास्त समस्त शत्रुः प्रमोदते मारुतजं श्रीमन्तं हनुमन्तमार्तरिपुभिद्भूभ्रत्तरुभ्राजितं चाल्पद्बालधिबन्धवैरिनिचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिसङ्गनेत्रनलिनं भूभङ्गमङ्गस्फुरा रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्र मौञ्जजिन् युगदेहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तं कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथानीय स्वाहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थये प्रार्थितं हनुमानञ्जनीशूनो महाबलपराक्रम लोलं लाङ्गूलपातेन ममाराति निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलल्लाङ्गूलपातेन ममाराति निपातय अच्छयन्नपि पिङ्गाक्ष क्षितिशोकभयङ्कर लोलल्लाङ्गूलपातेन ममाराति निपातय रुद्रावतार संसार दुःख भारापहारक लोलल्लाङ्गूलपातेन ममाराति निपातय श्रीरामचरणाम्भोज मधुपायतमानस लोलल्लाङ्गूलपातेन ममाराति निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममाराति निपातय सीता विरहबारीस मग्न सीते सतारक लोलल्लाङ्गूलपातेन ममाराति निपातय रक्षो राज प्रतापाग्नि दह्यमान जगद्घन लोलल्लाङ्गूलपातेन ममाराति निपातय ग्रस्ताशेष जगत्स्वास्थ राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममाराति निपातय पुच्छगुच्छ स्फरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममाराति निपातय जगन्मनो दुरुल्लङ्घ पारावार विलङ्घन लोलल्लाङ्गूलपातेन ममाराति निपातय स्मृतमात्र समस्तेष्ट पूरक प्रणत प्रिय लोलल्लाङ्गूलपातेन ममाराति निपातय रात्रिञ्चर चमूरासि कर्तनैक विकर्तन लोलाल्लाङ्गूलपातेन ममाराति निपातय जानकी जानकी जानि प्रेम पात्र परन्तप लोलाल्लाङ्गूलपातेन ममाराति निपातय भीमादिक महावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममाराति निपातय वैदेही विरहक्ला रामरोषैक विग्रह लोलल्लाङ्गूलपातेन ममाराति निपातय वज्राङ्ग नखदंश्रेष्ठ वज्रि वज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममाराति निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममाराति निपातय लक्ष्मण प्राण सन्त्राण त्राता तीक्ष्ण करान्वय लोलल्लाङ्गूलपातेन ममाराति निपातय रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममाराति निपातय द्रोणाचल समुच्छेप समुच्छिप्तारि वैभव लोलल्लाङ्गूलपातेन ममाराति निपातय सीताशीर्वाद सम्पन्न समस्ता भयवाक्षत लोलल्लाङ्गूलपातेन ममाराति निपातय इत्येवमस्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठे स्वयं यः स शीघ्रमेवास्त समस्त शत्रुः प्रमोदते मारुतज प्रसादां श्रीमन्तं हनुमन्तमार्तरिपुभिद्भूभ्रत्तरुभ्राजितं चाल्पद्बालधिबन्धवैरिनिचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिसङ्गनेत्रनलिनं भूभङ्गमङ्गस्फुरा रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्र मौञ्जजिन् युगदेहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तं कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथानीय स्वाहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थये प्रार्थितं हनुमानञ्जनीशूनो महाबलपराक्रम लोलं लाङ्गूलपातेन ममाराति निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलल्लाङ्गूलपातेन ममाराति निपातय अच्छयन्नपि पिङ्गाक्ष क्षितिशोकभयङ्कर लोलल्लाङ्गूलपातेन ममाराति निपातय रुद्रावतार संसार दुःख भारापहारक लोलल्लाङ्गूलपातेन ममाराति निपातय श्रीरामचरणाम्भोज मधुपायतमानस लोलल्लाङ्गूलपातेन ममाराति निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममाराति निपातय सीता विरहबारीस मग्न सीते सतारक लोलल्लाङ्गूलपातेन ममाराति निपातय रक्षो राज प्रतापाग्नि दह्यमान जगद्घन लोलल्लाङ्गूलपातेन ममाराति निपातय ग्रस्ताशेष जगत्स्वास्थ राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातीन्निपातय पुच्छ गुच्छ स्फरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जगन्मनो दुरुल्लङ्घ पारावार विलङ्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय स्मृतमात्र समस्तेष्ट पूरक प्रणत प्रिय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रात्रिञ्चर चमूरासि कर्तनैक विकर्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जानकी जानकी जानि प्रेम पात्र परन्तप लोलल्लाङ्गूलपातेन ममारातीन्निपातय भीमादिक महावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय वैदेही विरहक्ला राम रोषैक विग्रह लोलल्लाङ्गूलपातेन ममारातीन्निपातय वज्राङ्ग नखदंश्रेष्ठ वज्रि वज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममारातीन्निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातीन्निपातय लक्ष्मण प्राण सन्त्राण त्राता तीक्ष्ण करान्वय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममारातीन्निपातय द्रोणाचल समुच्छेप समुच्छिप्तारि वैभव लोलल्लाङ्गूलपातेन ममारातीन्निपातय सीताशीर्वाद सम्पन्न समस्ता भयवाक्षत लोलल्लाङ्गूलपातेन ममारातीन्निपातय इत्येवमस्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठे स्वयं यः स शीघ्रमेवास्त समस्त शत्रुः प्रमोदते मारुतज प्रसादां श्रीमन्तं हनुमन्तमार्तरिपुभित् भूभृत्तरुभ्राजितं चाल्पद्बालधिबन्धवैरिनिचयं चामीकराद्रिप्रभम् अष्टौ रक्तपिसङ्गनेत्रनलिनं भूभङ्गमङ्गस्फुरा रोद्यच्चण्डमयूखमण्डलमुखं दुःखापहं दुःखिनां कौपीनं कटिसूत्र मौञ्जजिन् युगदेहं विदेहात्मजा प्राणाधीश पदारविन्दनिरतं स्वान्तं कृतान्तं द्विषां ध्यात्वैवं समराङ्गणस्थितमथानीय स्वाहृत्पङ्कजे सम्पूज्याखिलपूजनोक्तविधिना सम्प्रार्थये प्रार्थितं हनुमानञ्जनीशूनो महाबलपराक्रम लोलं लाङ्गूलपातेन ममारातीन्निपातय मर्कटाधिपमार्तण्ड मण्डलग्रासकारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय अच्छयन्नपि पिङ्गाक्ष क्षितिशोकभयङ्कर लोलल्लाङ्गूलपातेन ममारातीन्निपातय रुद्रावतार संसार दुःखभारापहारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय श्रीरामचरणाम्भोज मधुपायतमानस लोलल्लाङ्गूलपातेन ममारातीन्निपातय बालिकोदरदक्लान्त सुग्रीवोन्मोचन प्रभो लोलल्लाङ्गूलपातेन ममारातीन्निपातय सीता विरहबारी वारीश मग्नसीते सतारका लोलल्लाङ्गूलपातेन ममारातीन्निपातय रक्षो राजप्रतापाग्नि दह्यमान जगद्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय ग्रस्ताशेष जगत्स्वास्थ राक्षसाम्भोधिमन्दर लोलल्लाङ्गूलपातेन ममारातीन्निपातय पुच्छगुच्छ स्फरद्भूमि जगद्दग्धारिपत्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जगन्मनो दुरुल्लङ्घ पारावारविलङ्घन लोलल्लाङ्गूलपातेन ममारातीन्निपातय स्मृतमात्र समस्तेष्टपूरक प्रणत प्रिय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रात्रिञ्चर चमूरासि कर्तनैक विकर्तन लोलल्लाङ्गूलपातेन ममारातीन्निपातय जानकी जानकी जानि प्रेम पात्र परन्तप लोलल्लाङ्गूलपातेन ममारातीन्निपातय भीमादिक महावीर वीरावेशावतारक लोलल्लाङ्गूलपातेन ममारातीन्निपातय वैदेही विरहक्ला रामरोषैक विग्रह लोलल्लाङ्गूलपातेन ममारातीन्निपातय वज्राङ्ग नखदंश्रेष्ठ वज्रि वज्रावगुण्ठन लोलल्लाङ्गूलपातेन ममारातीन्निपातय अखर्व गर्व गन्धर्व पर्वतोद्भेदनस्वर लोलल्लाङ्गूलपातेन ममारातीन्निपातय लक्ष्मण प्राण सन्त्राण त्राता तीक्ष्णकरान्वय लोलल्लाङ्गूलपातेन ममारातीन्निपातय रामाधिविप्रयोगार्थ भरताद्यार्तिनाशन लोलल्लाङ्गूलपातेन ममारातीन्निपातय द्रोणाचल समुच्छेप समुच्छिप्तारि वैभव लोलल्लाङ्गूलपातेन ममारातीन्निपातय सीताशीर्वाद सम्पन्न समस्ता भयवाक्षत लोलल्लाङ्गूलपातेन ममारातीन्निपातय इत्येवमस्वत्थतलोपविष्टः शत्रुञ्जयं नाम पठे स्वयं यः सशीघ्रमेवास्त समस्त शत्रुः प्रमोदते मारुतज प्रसादात्। ॐ इति लाङ्गूलास्त्र शत्रुञ्जय हनुमतस्तोत्रं सम्पूर्णम्। ॐ हनु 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 हनुमते नमः।